श्री दुर्गा अष्टोत्तर शतनाम श्री दुर्गा सप्तशती के मंगलाचरण मंत्रों में से एक है। इसमें भगवान शिव बताते हैं कि दुर्गा या सती को 108 नामों से संबोधित कर प्रसन्न किया जा सकता है। जो प्रतिदिन सच्ची श्रद्धा भाव व पवित्रता के साथ दुर्गा अवतार के इन 108 नामों को पढ़ते हैं, उन्हें त्रिलोक में कुछ भी प्राप्त करना असंभव नहीं रहता। ऐसे व्यक्तियों को सुख, धन, विलासिता, वंशज व वंशावली, हाथी, धर्म, अर्थ, काम, मोक्ष जैसे लाभ प्राप्त होते हैं एवं अंत में मोक्ष को प्राप्त होते हैं। इन नामों का उच्चारण ओम नमः के साथ करना तीव्र फलदायी माना गया है। देवी के 108 नाम: ओम सती नमः, ओम साध्वी नमः, ओम भवप्रीता नमः, ओम भवानी नमः, ओम भवमोचनी नमः, ओम आर्या नमः, ओम दुर्गा नमः, ओम जाया नमः, ओम आद्या नमः, ओम त्रिनेत्रा नमः, ओम शूलधारिणी नमः, ओम पिनाकधारिणी नमः, ओम चित्रा नमः, ओम चंद्रघंटा नमः, ओम महातपा नमः, ओम मनः नमः, ओम बुद्धि नमः, ओम अहंकारा नमः, ओम चित्तरूपा नमः, ओम चिता नमः, ओम चिति नमः, ओम सर्वमंत्रमयी नमः, ओम सत्ता नमः, ओम सत्यानंद स्वरूपिणी नमः, ओम अनंता नमः, ओम भाविनी नमः, ओम भाव्या नमः, ओम भव्या नमः, ओम अभव्या नमः, ओम सद्गति नमः, ओम शांभवी नमः, ओम देवमाता नमः, ओम चिंता नमः, ओम रत्नप्रिया नमः, ओम सर्वविद्या नमः, ओम दक्ष कन्या नमः, ओम दक्ष यज्ञ विनाशिनी नमः, ओम अपर्णा नमः, ओम अनेक वर्णा नमः, ओम पाटला नमः, ओम पाटलावती नमः, ओम पटांबर परिधाना नमः, ओम कलमंजिर रंजनी नमः, ओम अमे विक्रमा नमः, ओम क्रूरा नमः, ओम सुंदरी नमः, ओम सुर सुंदरी नमः, ओम वनदुर्गा नमः, ओम मातंगी नमः, ओम मतंग मुनि पूजिता नमः, ओम ब्राह्मी नमः, ओम माहेश्वरी नमः, ओम ऐन्द्री नमः, ओम कौमारी नमः, ओम वैष्णवी नमः, ओम चामुंडा नमः, ओम वाराही नमः, ओम लक्ष्मी नमः, ओम पुरुषाकृति नमः, ओम विमला नमः, ओम उत्कर्षिणी नमः, ओम ज्ञाना नमः, ओम क्रिया नमः, ओम नित्या नमः, ओम बुद्धिदा नमः, ओम बहुला नमः, ओम बहुल प्रेमा नमः, ओम सर्ववाहन वाहना नमः, ओम निशुंभ शुंभ हननी नमः, ओम महिषासुरमर्दिनी नमः, ओम मधुकैटभहंत्री नमः, ओम चंड मुंड विनाशिनी नमः, ओम सर्व असुर विनाशिनी नमः, ओम सर्वदानवघातिनी नमः, ओम सत्या नमः, ओम सर्वास्त्रधारिणी नमः, ओम अनेक शस्त्रहस्ता नमः, ओम अनेकास्त्रधारिणी नमः, ओम कुमारी नमः, ओम एक कन्या नमः, ओम कैशोरी नमः, ओम युवती नमः, ओम यति नमः, ओम अप्रौढ़ा नमः, ओम प्रौढ़ा नमः, ओम वृद्ध माता नमः, ओम बलप्रदा नमः, ओम महोदरी नमः, ओम मुक्तकेशी नमः, ओम घोर रूपा नमः, ओम महाबला नमः, ओम अग्निज्वाला नमः, ओम रौद्रमुखी नमः, ओम कालरात्रि नमः, ओम तपस्विनी नमः, ओम नारायणी नमः, ओम भद्रकाली नमः, ओम विष्णुमाया नमः, ओम जलोदरी नमः, ओम शिवदूती नमः, ओम कराली नमः, ओम अनंता नमः, ओम परमेश्वरी नमः, ओम कात्यायनी नमः, ओम सावित्री नमः, ओम प्रत्यक्षा नमः, ओम ब्रह्मवादिनी नमः, ओम सर्वशास्त्रमय नमः।